ஸ்ரீ குருபியோ நமஹ. அனைவருக்கும் நமஸ்காரம். இன்று குருவாரத்தில் நாம் அப்பனாச்சாரியர் இயற்றிய ஸ்ரீ ராகவேந்திர கவச்சம் சொல்லலாம். இது ஒருவரது பாபங்களை அழித்து அவரை தூய்மையாக்குகிறது, புண்ணியத்தை அதிகரிக்கிறது, அனைத்து நோய்களையும் நீக்குகிறது. செவி பிரச்சனை, கண் சார்ந்த நோய், பேச்சு திறன் சார்ந்த பிரச்சனை, வயிற்று உபாதை என எந்த நோயாக இருந்தாலும் இந்த கவச்சம் சொல்ல கேட்க விரைவில் நோய்களிலிருந்து விடுபட உதவும் அற்புத ஸ்தோத்திரம் இது. பேய் பிசாசு, பில்லி சூனியம் போன்ற துஷ்ட சக்திகளும் தூர விலகும். இதை சொல்பவர் கேட்பவர் வாழ்வில் நிறைந்த செல்வம், நீண்ட ஆயுள், ஆரோக்கியம், அழகான மனைவி, சந்தானம், மகிழ்ச்சியான வாழ்வு, பக்தி, அறிவு, புகழ் என சகலமும் பெறுவார்கள் என்று இந்த ஸ்தோத்திரத்தோட பல ஸ்ருதி சொல்கிறது. நாம ஸ்தோத்திரத்தை பார்க்கலாம். ஸ்ரீ அப்பண்ணாச்சாரிய கிருத்த ஸ்ரீ ராகவேந்திர கவச்சம். अथ श्रीराघवेन्द्रकवचं। कवचं श्रीराघवेन्द्रस्य यतीन्द्रस्य महात्मनः वक्ष्यामि गुरुवर्यस्य वाञ्छितार्थप्रदायकं। ऋषिरस्यापणाचार्यः छन्दोऽनुष्टुप् प्रकीर्तितं। देवता श्रीराघवेन्द्र गुरुरिष्टार्थसिद्धये। अष्टोत्तरशतं जप्यं भक्तियुक्तेन चेतसा। उद्यत्प्रद्योतन द्योत धर्मकूर्मासने स्थितं। कद्यो कद्योतनद्योत धर्मकूर्मासने स्थितं। धृतकाषाय वसनं तुलसीहारवक्षसं। दोर्दण्डविलसद्दण्ड कमण्डलविराजितम्। अभयज्ञानमुद्राक्ष मालालोलकराम्बुजं। योगीन्द्रवन्द्यपादाब्जं राघवेन्द्रगुरुं भजे। शिरो रक्षतु मे नित्यं राघवेन्द्रोऽखिलेष्टदः। पापाद्रिपाटने वज्रः केशान् रक्षतु मे सदा। क्षमासुरगुणाधीशो मुखं रक्षतु मे गुरुः। हरिसेवालब्ध सर्व सम्पत्पालं ममावतु। देवस्वभावोऽवतु मे दृशौ तत्त्वप्रदर्शकः। इष्टप्रदाने कल्पदृक् श्रोत्रे श्रुत्यर्थबोधकः। भव्यस्वरूपो मे नासां जिह्वामेवतु भव्यकृत्। आस्यं रक्षतु मे दुःख तूलसङ्गाग्निचर्यकः। सुखधैर्यादिसुगुणो भ्रुवौ मम सदावतु। ओष्ठौ रक्षतु मे सर्व ग्रहनिग्रहशक्तिमान्। उपप्लवो दधे सेतुर्दन्तान् रक्षतु मे सदा। निरस्तदोषो मे पातु कपोलौ सर्वपालकः। निरवद्य महावेशः कण्ठं मेवतु सर्वदा। कर्णमूले तु प्रत्यर्थी मूकत्वाकरवाङ्मम। परवादिजये पातु हस्तौ सत्तत्त्ववादकृत्। करौ रक्षतु मे विद्वत् परिज्ञेय विशेषवान्। वाग्वैखरी भव्यशेष जयी वक्षस्थलं मम। सती सन्तानसम्पत्ति भक्तिज्ञानादिवृद्धिकृत्। स्तनौ रक्षतु मे नित्यं शरीरावद्यहानिकृत्। पुण्यवर्धनपादाब्जाभिषेकजलसञ्चयः। नाभिं रक्षतु मे पार्श्वौ द्युनदीतुल्यसद्गुणः। पृष्ठं रक्षतु मे नित्यं तापत्रयविनाशकृत्। कटिं मे रक्षतु सदा वन्द्या सत्पुत्रदायकः। जघनं मेवतु सदा व्यङ्गस्वङ्गसमृद्धिकृत्। गुह्यं रक्षतु मे पाप ग्रहारिष्टविनाशकृत्। भक्तागविध्वंसकर निजमूर्तिप्रदर्शकः। मूर्तिमान् पातु मे रोमं राघवेन्द्रो जगद्गुरुः। सर्वतन्त्रस्वतन्त्रोऽसौ जानुनी मे सदावतु। जङ्घे रक्षतु मे नित्यं श्रीमद्वमतवर्धनः। विजयीन्द्रकराब्जोत्थ सुधीन्द्रवरपुत्रकः। गुल्फौ राघवेन्द्रो मे यतिराट् सर्वदावतु। पादौ रक्षतु मे सर्व भयहारी कृपानिधिः। ज्ञानभक्ते सुपुत्रायुर्यशस्श्रीपुण्यवर्धनः। करपादाङ्गुली सर्वा ममावतु जगद्गुरुः। प्रतिवादि जयस्वान्त भेदचिह्नादरो गुरुः। नखानवतु मे सर्वान् सर्वशास्त्रविशारदः। अपरोक्षीकृतश्रीशः प्राच्यां दिशि सदावतु सदक्षिणे चावतु मां समुपेक्षितभावजः अपेक्षितप्रदाता च प्रतीच्यामवतु प्रभुः। दया दाक्षिण्य वैराग्य वाक्पाटवमुखाङ्कितः सदोदीच्यामवतु मां शापानुग्रहशक्तिमान् निखिलेन्द्रियदोषघ्नो महानुग्रहकृद्गुरुः। अधश्चोर्ध्वं चावतु माम् अष्टाक्षरमनूदितम् आत्मात्मीयाघराशिघ्नो मां रक्षतु विदिक्षु च चतुर्णां च पुमर्थानां दाता प्रातः सदावतु सङ्ग्रामेऽवतु मां नित्यं तत्त्ववित्सर्वसौख्यकृत्। मध्याह्ने गम्य महिमा मां रक्षतु महायशाः मृतपोतप्राणदाता सायाह्ने मां सदावतु वेदिस्थ पुरुषो जीवी निशीथे पातु मां गुरुः। वह्निस्थमालिकोद्धर्ता वह्नितापात् सदावतु समग्रटीका व्याख्याता गुरुर्मे विषयेवतु कान्तारेवतु मां नित्यं भाटसङ्ग्रहकृद्गुरुः। सुधा परिमलोद्धर्ता स्वच्छन्दस्तु सदावतु राजचोरविषव्याधि यादो वन्यमृगादिभिः अपस्मारापहर्ता नः शास्त्रवित् सर्वदावतु गतौ सर्वत्र मां पातु पनिषदर्थकृद्गुरुः। ऋग्व्याख्यान् कृदाचार्यः स्थितौ रक्षतु मां सदा मन्त्रालयनिवासी मां जाग्रत्काले सदावतु न्यायमुक्तावलीकर्ता स्वप्ने रक्षतु मां सदा मां पातु चन्द्रिका व्याख्या कर्ता सुप्तौ हि तत्त्वकृत् सुतन्त्रदीपिका कर्ता मुक्तौ रक्षतु मां गुरुः। गीतार्थसङ्ग्रहकरः सदा रक्षतु मां गुरुः। श्रीमध्वमतदुग्धाब्धि चन्द्रोऽवतु सदा नखः। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं य इदं पठते नित्यं नियमेन समाहितः अदृष्टिः पूर्णदृष्टिः स्यात् एडमूकोऽपि वाक्पतिः। पूर्णायुः पूर्णसम्पत्ति भक्तिज्ञानाभिवृद्धिकृत् पीत्वा वारिनरो येन कवचेनाभिमन्त्रितं जहाति कुक्षिगान् रोगान् गुरुवर्यप्रसादतः प्रदक्षिणनमस्कारान् गुरोर्वृन्दावनस्य यः करोति परया भक्त्या तदेतत्कवचं पठन् पङ्गुः कोणिश्च पौगण्डः पूर्णाङ्गो जायते ध्रुवं शेषाश्च कुष्ठपूर्वाश्च नश्यन्त्यामयराशयः। अष्टाक्षरेण मन्त्रेण स्तोत्रेण कवचेन च वृन्दावने सन्निहितमभिषिच्य यथाविधि यन्त्रे मन्त्राक्षराण्यष्टौ विलिख्यात्र प्रतिष्ठितं षोडशैरुपचारैश्च सम्पूज्य त्रिजगद्गुरुम् अष्टोत्तरशताख्याभिर्अर्चयेत् कुसुमादिभिः फलैश्च विविधैरैव गुरोरर्चां प्रकुर्वतः नामश्रवणमात्रेण गुरुवर्यप्रसादतः भूतप्रेतपिशाचाद्या विद्रवन्ति दिशो दश। पठेदेतत्त्रिकं नित्यं गुरोर्वृन्दावनान्तिके दीपं संयोज्य विद्यावान् सभासु विजयी भवेत्। राजचोरमहाव्याघ्र सर्पनक्रादिपीडनात् कवचस्य प्रभावेन भयं तस्य न जायते। सोमसूर्योपरागादि काले वृन्दावनान्तिके कवचादित्रिकं पुण्यम् अपनाचार्यदर्शितं जपेद्यः सधनं पुत्रान् भार्यां च सुमनोरमां ज्ञानं भक्तिं च वैराग्यं भुक्तिं मुक्तिं च शाश्वतीं सम्प्राप्य मोदते नित्यं गुरुवर्यप्रसादतः। इति श्रीमदप्पणाचार्यविरचितं श्रीराघवेन्द्रकवचं सम्पूर्णं। श्रीगुरुभ्यो नमः। हरिः ओम्।